श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीहंसगुह्यस्तोत्रं श्रीप्रजापतिरुवाच नमः परायाविदथानुभूतये गुणत्रयाभासनिमित्तबन्धवे अदृष्टदाम्ने गुणतत्त्वबुद्धिभिः निवृत्तमानाय ददे स्वयं भुवे न यस्य सख्यं पुरुषोर्वैति सख्युः सखावसन् सम्भसतः पुरेऽस्मिन् गुणो यथा गुन क्तदुष्टेः तस्मै महेशाय नमस्करोमि देहो सवोक्षां मनवो भूतमात्रा नात्मानमन्यं च विदुः परं यत् सर्वं पुमान् वेदगुणाश्च तज्जो न वेद यदो परामो मनसो स्मृति दुष्टस्मृतिसम्प्रमोषात् यीयते केवलया स्तया हंसाय तस्मै शुचिसद्मने नमः मनीषिणोद्धदि सन्निवेशितं स्वशक्तिभिर्नवभिश्च त्रिवृद्भिः वह्निं यथा दारुणिपाञ्चदश्यं मनीषया निष्कर्षति गूढं स वै ममाशेषविशेषमाया निषेधनिर्वाणसुखानुभूतिः स सर्वनामा स च विश्वरूपः प्रसीदतामणिरक्ताम् शक्ति यद्यक् निरुक्तं वचसा निरूपितं धियाक्षभिर्वां मनसा वोतयस्य मा भूस्वरूपं गुणरूपं हि तत्तत् स वै गुणापाय विसर्गलक्षणः यस्मिन् यतो येन च यस्य यस्मै यद्यो यथा कुरुते कार्यते च परावरेषां परमं प्राक् प्रसिद्धं तद्ब्रह्म तद्वेतुरनन्यदेकं यच्छक्तयो वदतां वादिनां वै विवादसंवाद भुवो भवन्ति कुर्वन्ति चैषां मुहुरात्ममोहं तस्मै नमोऽनन्तगुणाय भूम्ने अस्तीति नास्तीति च वस्तुनिष्ठयोः एकस्तयोभिर्भिन्नविरुद्धधर्मयोः अवेक्षितं किञ्चन योगसांख्ययोः समं परं ह्यनुकूलं बृहत्तत् योनुग्रहां भजता पादमूलम अनामो भगवान्त ना रूपा चर्मकर्म भजे सख्यम परम प्राकृते ज्ञान प्राकृतर्जान पतैर्जना देहगतो देहगत विभाति यथा माश्रितो गुण स ईश्वर मे कुताथम श्री हमसुह्य समाप्तम्